श्री महालक्ष्मी स्तोत्रम पुरंदर उवाच नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततम् महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्माशायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसंपत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्यै च हर्षदात्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः चंद्रशोभास्वरूपायै च रत्नपद्ये च शोभने संपत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः नमो वृत्तिस्वरूपायै वृत्तिदायै नमो नमः वैकुंठे या महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिंद्रगेहे राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिः सागरे जाता दक्षिणा यज्ञगामिनी अदितिर्देव माता त्वं कमला कमलालया स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुंधरा शुद्धसत्त्वस्वरूपा त्वं नारायण परायणा क्रोधहिंसावर्जिता च वरदा शारदा शुभा परमार्थ प्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शश्वत सर्वं यया विना सर्वोषां च परा माता सर्वबान्धवरूपिणी धर्मार्थ काम मोक्षाणां त्वं च कारण रूपिणी यथा माता स्तनांधानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनांधस्तु स च जीवति देवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मयि प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी अहं यावत् त्वया हीनो बन्धुहीनश्च भिक्षुकः सर्वसंपद्विहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च इत्युक्त्वा च महेन्द्रश्च सर्वैस्सुरगणैः सह प्रणनां शास्त्रुनेत्रो मूर्ध्ना चैव पुनः पुनः ब्रह्मा च शंकरश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां सुमनोहरं केशवाय ददौ लक्ष्मीः संतुष्टासुरसंसदि ययुर्देवाश्च संतुष्टाः स्वं स्वं स्थानं च नारद देवी ययो हरे स्थानं हृष्टा शिरो दशायिनः ययत्तुश्चैव स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रतिपूर्वकम् इदं स्तोत्रं महापुण्यं
त्रिसंध्यं यः पठेन् नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्। पञ्चलक्ष जपेनैव स्तोत्र सिद्धिः भवेन्द्रणम्। सिद्धस्तोत्रं यदि पठेत् मासमेकं तु संततम्। महासुखी च राजेन्द्रो भविष्यति न संशयः। पुरंदर उवाच नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः। पद्मपत्रेक्षणायै च पद्माशायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसंपत्स्वरूपिण्यै सर्वाराध्यै नमो नमः। हरिभक्तिप्रदात्यै च हर्षदात्यै नमो नमः। कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः। चंद्रशोभास्वरूपायै च रत्नपद्ये च शोभने। सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः। नमो वृत्तिस्वरूपायै वृत्तिदायै नमो नमः। वैकुंठे या महालक्ष्मी या लक्ष्मी क्षीरसागरे। स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नृपालये। गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता। सुरभिः सागरे जाता दक्षिणा यज्ञगामिनी। अदितिर्देव माता त्वं कमला कमलालया। स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुंधरा। शुद्धसत्त्वस्वरूपा त्वं नारायण परायणा। क्रोधहिंसावर्जिता च वरदा शारदा शुभा। परमार्थप्रदा त्वं च हरिदास्य प्रदा परा। यया विना जगत सर्वं भस्मीभूतमसारकं। जीवन्मृतं च विश्वं च शश्वत् सर्वं यया विना। सर्वोषां च परा माता सर्वबान्धवरूपिणी। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। यथा माता स्तनान्धानां शिशूनां शैशवे सदा। तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः। मातृहीनस्तनान्धस्तु स च जीवति देवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मयि प्रसन्ना भवाम्बिके। वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। अहं यावत् त्वया हीनो बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं। प्रभावं च प्रतापं च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमेश्वर्यमेव च। इत्युक्त्वा च महेन्द्रश्च सर्वैस्सुरगणैः सह प्रणनां शास्त्रुनेत्रो मूर्ध्ना चैव पुनः पुनः। ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः। देवेभ्यश्च वरं दत्त्वा पुष्पमालां सुमनोहरम्। केशवाय ददौ लक्ष्मीः संतुष्टा सुरसंसदी। ययुर्देवाश्च संतुष्टाः
स्वं स्वं स्थानं च नारद देवी ययो हरे स्थानं हृष्टा शीरो दशायिनः ययस्तुश्चैव स्वगृहं ब्रह्मेशानो च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसंध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् पञ्चलक्षजपेनैव स्तोत्रसिद्धिः भवेन्द्रणं सिद्धस्तोत्रं यदि पठेत् मासमेकं तु सन्ततं महासुखी च राजेन्द्रो भविष्यति न संशयः पुरंदर उवाच नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्माशायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसंपत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्यै च हर्षदात्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः चंद्रशोभास्वरूपायै च रत्नपद्ये च शोभने संपत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः नमो वृत्तिस्वरूपायै वृत्तिदायै नमो नमः वैकुंठे या महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिंद्रगेहे राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणा गेहे च गृहदेवता सुरभिः सागरे जाता दक्षिणा यज्ञगामिनी अदितिर्देव माता त्वं कमला कमलालया स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुंधरा शुद्धसत्त्वस्वरूपा त्वं नारायण परायणा क्रोधहिंसावर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शस्सत् सर्वं यया विना सर्वोषां च परा माता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनान्धस्तु स च जीवति देवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मयि प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी अहं यावत् त्वया हीनो बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च इत्युक्त्वा च महेन्द्रश्च सर्वैस्सुरगणैः सह प्रणनां शास्त्रुनेत्रो मूर्ध्ना चैव पुनः पुनः ब्रह्मा च शंकरश्चैव
शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां सुमनोहरं केशवाय ददौ लक्ष्मीः संतुष्टासुरसंसदि ययुर्देवाश्च संतुष्टाः स्वं स्वं स्थानं च नारद देवी ययो हरे स्थानं हृष्टा शिरो दशायिनः ययत्तुश्चैव स्वग्रहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् पञ्चलक्ष्यजपेनैव स्तोत्रसिद्धिः भवेन्द्रणं सिद्धस्तोत्रं यदि पठेत् मासमेकं तु सन्ततं महासुखी च राजेन्द्रो भविष्यति न संशयः पुरन्दर उवाच नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्माशायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसंपत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्यै च हर्षदात्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै च रत्नपद्ये च शोभने सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः नमो वृत्तिस्वरूपायै वृत्तिदायै नमो नमः वैकुण्ठे या महालक्ष्मीः या लक्ष्मीः क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिः सागरे जाता दक्षिणायज्ञगामिनी अदितिर्देवमाता त्वं कमला कमलालया स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शस्सत्सर्वं यया विना सर्वोषां च परा माता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनान्धस्तु स च जीवति देवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मयि प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी अहं यावत् त्वया हीनो बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च
सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वर्यमेव च इत्युक्त्वा च महेन्द्रश्च सर्वैसुरगणैस्सह प्रणनाम शास्त्रुनेत्रो मूर्धना चैव पुनः पुनः ब्रह्मा च शंकरश्चैव शेषो धर्मश्च केशवः सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां सुमनोहरं केशवाय ददौ लक्ष्मीः संतुष्टा सुरसंसदि ययुर्देवाश्च संतुष्टाः स्वं स्वं स्थानं च नारद देवी ययो हरे स्थानं हृष्टा शिरो दशायिनः ययत्तुश्चैव स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् पञ्चलक्ष्यजपेनैव स्तोत्रसिद्धिः भवेन्द्रणं सिद्धस्तोत्रं यदि पठेत् मासमेकं तु सन्ततं महासुखी च राजेन्द्रो भविष्यति न संशयः पुरन्दर उवाच नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्माशायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसंपत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्यै च हर्षदात्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै च रत्नपद्ये च शोभने सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः नमो वृत्तिस्वरूपायै वृत्तिदायै नमो नमः वैकुण्ठे या महालक्ष्मीः या लक्ष्मीः क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राजलक्ष्मीर्नृपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिः सागरे जाता दक्षिणा यज्ञगामिनी अदितिर्देवमाता त्वं कमला कमलालया स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शस्सत्सर्वं यया विना सर्वोषां च परा माता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनान्धस्तु स च जीवति देवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मयि प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं
देहि मह्यं सनातनी, अहम् यावत् त्वया हीनो बंधुहीनश्च भिक्षुकः सर्वसंपद्विहीनश्च तावदेव हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं, प्रभावं च प्रतापं च सर्वाधिकारमेव च, जयं पराक्रमं युद्धे परमेश्वर्यमेव च। इत्युक्त्वा च महेन्द्रश्च सर्वैस्सुरगणैः सह प्रणनां शास्त्रुनेत्रो मूर्ध्ना चैव पुनः पुनः, ब्रह्मा च शङ्करश्चैव शेषो धर्मश्च केशवः। सर्वे चक्रुः परिहारं सुरार्थे च पुनः पुनः, देवेभ्यश्च वरं दत्त्वा पुष्पमालां सुमनोहरम्। केशवाय ददौ लक्ष्मीः संतुष्टासुरसंसदि, ययुर्देवाश्च संतुष्टाः स्वं स्वं स्थानं च नारद। देवी ययौ हरे स्थानं हृष्टा शिरो दशायिनः, ययत्तुश्चैव स्वगृहं ब्रह्मेशानौ च नारद। दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रतिपूर्वकम्, इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। कुबेरतुल्यः स भवेत् राजराजेश्वरो महान्, पञ्चलक्ष्यजपेनैव स्तोत्रसिद्धिः भवेन्द्रणम्। सिद्धस्तोत्रं यदि पठेत् मासमेकं तु सन्ततम्, महासुखी च राजेन्द्रो भविष्यति न संशयः।